असाः यदा बद्धन्दाक्षायणा हिरण्यं सदानेकाय सुमनस्य मानाः तत्ते बध्नाम् जायोषे वर्चासे बलाय दीर्घायित्वाय सदशारदाय नैनं रक्षां धनपि सा चास्ताहं ते देवानां मोजः प्रथमजं चेतत् यो बिभर्ति दाक्षायणं हिरण्यं तु देवेषु कृणुते दीर्घमायुः अपां तेजो ज्योतिरोजो बलञ्च वनस्पतेनामदवीर्याणि इन्द्रायवेन्द्रियाण्यदि धारयामो अस्मिन्दक्षामाणो बिभरद्धिरण्यम् समानां मासामृतभिष्ट्वा वयं तं वत्सरस्य पयासा विपर्मि इन्द्राग्ने विश्वे देवास्तेनो मन्यन्त मह्रूणीयमानाः वेदस्तत्त्वस्यत्परमङ्गुहायत् अचस्पदाय पवस्ववृष्णोः गणशुभ्यां गभस्ति भूतः देवो देवेभ्यः पवस्व येषां भागोऽसि मधो मतिर्नगिषस्कृधी यत्ते सोमादाभ्यन्नामजाग्रेभि तस्मै ते सोमसोमाय स्वाहा स्वाहोर्वन्तरिक्षमन्वेमे स्वाङ्कृतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः मनस्त्वाष्टु स्वाहा त्वा स्वभव सूर्याय देवेभ्यस्त्वामरेचिपेभ्यो देवोऽग्नसो यस्मै त्वेळेः तत्सत्यमुपरिप्लुता भङ्गेन हतोऽसौ फट्प्राणायत्वा उपायामगृहीतोऽस्यन्तर्यच्छमघवन् पाहि सोमम् पुरुष्यरायो वेषो यजस्व अन्तस्ते द्यावा पृथिवी दधाम्यन्तर्दधाम् न्युर्वन्तरिक्षम् सजोर्देवेभिरवरेः परेश्चान्तर्यामेम घवन्मादयस्व स्वाहोर्वन्तरिक्षमन्वेमे स्वाङ्कृतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः मनस्त्वाष्टु स्वाहा त्वा स्वभव सूर्याय देवेभ्यः स्वामरेचिपेभ्य उदनायत्वा आवायों भूषशुचिप उपानः सहस्रं नियुतो विश्ववाराम् उपोते अन्धो मध्यमयामि यस्य देवदधिषे पूर्वपेयम् वायवे त्वा इन्द्रवायो इमे सुता उपप्रयोभिरागतम् इन्दवो वा मुषन्तिः उपयामगृहीतोऽसि वायव इन्द्रवायुभ्यः कैषते योनिः सजोषोऽभ्याम् त्वा अयं वा मित्रावरुणा सुतस्वमारुतावृध ममेदिह श्रोतग्हवम् उपयामगृहीतोऽसि मित्रावरुणाभ्याम् त्वा रायावयज्ञसा सवोऽग्नसोमदेम हव्येन देवायवसेन गावः तान्धेनुं मित्रावरुणायुवन्नो विश्वाः धत्तमनापस्फरन्ते येषते यो नारतायुभ्याम् त्वा यापाङ्कश मधुमत्यश्वेन सुनृतावति
तया यज्ञमेक्षतम् उपयामगृहेदस्यश्वेभ्यान्वेषते यो निर्माद्वेभ्यान्त्वा तं प्रत्रथाः पूर्वथा विश्वधेमथा ज्येष्ठदाद्यं बर्हिषदग् स्वर्विदम् प्रतेचेनं वृजनं दोहसे धुने मा सञ्जयन्त मनुयासु वर्धसे उपयामगृहेतोऽसि षण्डायत्वा येषते योनिर्विरतां बाह्यपमृष्ट षण्डोः देवास्त्वा शुक्रप प्रणयन्त्वनाः दृष्टासे सुवीरोः वीरान् व्रजनयन् वरेभ्यभिरायस्पोषेण यजमानम् सञ्जग्माना दिवा पृथिव्या शुक्रशोः चिषानिरस्तषण्ड शुक्रस्य दिष्टानामसि अच्छन्नस्य ते देवसोमसुवेर्यस्य राजस्पोषस्य दधितारस्य मा स प्रथमा सज्ञस्कृतिर्विश्ववाहर सप्रथमो वरुणो मित्रो अग्निः सप्रथमो बृहस्पतिश्चिकित्वागस्तस्मा इन्द्राय सुतमाजोः तस्वाहा त्रम्बन्दः त्रमधोर्यत्स्वेट्टं यत्सुभृतं यत्स्वाहा अयं वेनश्चोदयत्पृश्ने गर्भो ज्योतिर्जरायो रजसो विमाने इममपाग्नसङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ते उपयामगृहेतोऽसि मर्कयत्वा मनो न येषु हवनेषु तिग्मं विपश्यच्छावणुतो द्रवन्त आयस्सर्याः बेस्तुविन्द्रम्नो अस्याश्रेणेताधिसङ्गभस्तौ एष ते योनिः प्रजाः पाह्यपमृष्टो मर्गोः देवास्त्वा मन्थिपा प्रणयन्त्वना दृष्टासे स्वप्रजा प्रजा प्रजनयन् वरेह्यभिरायस्पोषेण यजमानम् सञ्जग्माना दिवा पृथिव्या मन्थे मन्थिषोः चिषानिरस्तो मर्को मन्थिनोः दिष्टानामसे अच्छन्नस्य ते देवसोमसुवेर्यस्य रायस्पोषस्य दधितारस्य सा प्रथमा सज्ञस्कृतिर्विश्ववार सप्रथमो वरुणो मित्रो अग्निः सप्रथमो बृहस्पतिश्चिकित्वागस्तस्मा इन्द्राय सुतमाजोः तस्वाहा त्रम्बन्दः त्रमधोर्यत्स्वेट्टं यत्सुभृतं यत्स्वाहा ये देवासो दिव्येकादशस्थ पृथिव्या मध्येकादशस्था अप्सुक्षितो महिनैकादशस्थते देवासो यज्ञमिमञ्जोषध्वम् उपयामगृहेतोऽस्योऽग्रयणोऽसि स्वाहाग्रयणः पाहि यज्ञं पाहि यज्ञपतिम् विष्णुस्त्वामिन्द्रियेण बाध विष्णुं त्वं बाह्यभिः
सवनानि पाहि सोमः पवते सोमः पवते सोमः पवते अस्मै ब्रह्मणे पवते स्मै क्षत्राय पवते स्मै संवते यजमानाय पवते ऋषवोर्जे पवतेभ्य ओषधेभ्यः पवते द्यावा पृथिवेभ्यां पवते स्वभूताय पवते ब्रह्मवर्चसाय पवते विश्वेभ्यस्त्वा देवेभ्य एषते यो निर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहेतोसेन्द्रायत्वा बृहद्वा देवयस्वदौग्धायुवं गृह्णामि यत्त इन्द्र बृहद्वयस्तस्मै त्वा विष्णवे चैषते योनिरुग्धेभ्यस्त्वा देवेभ्यस्त्वा देवायुवं गृह्णामि यज्ञस्यायुषे मित्रावरुणाभ्यां त्वा देवायुवं गृह्णामि यज्ञस्यायुषे इन्द्राय त्वा देवायुवं गृह्णामि यज्ञस्यायुष इन्द्राग्निभ्यां त्वा देवायुवं गृह्णामि यज्ञस्यायुषे इन्द्राय त्वा देवायुवं गृह्णामि यज्ञस्यायुष इन्द्रा वरुणाभ्यां त्वा देवायुवं गृह्णामि यज्ञस्यायुषे इन्द्रा बृहस्पतिभ्यां त्वा देवायुवं गृह्णामि यज्ञस्यायुष इन्द्रा विष्णुभ्यां त्वा देवायुवं गृह्णामि यज्ञस्यायुषे मूर्धानं दिवो आरथ्यं पृथिव्या वैश्वानरमृत आजातमग्न्यम् कविज्ञसम्राजमते धिञ्जनाना मासन्नापात्रं जनयन्त देवोः उपयामगृहेतोऽसि ध्रुवोऽसि ध्रुवक्षेतर्ध्रुवाणां ध्रुवतमोच्युतानामच्युत क्षित्तमहा एष ते योनिर्वैश्वानराय त्वा ध्रुवं ध्रुवेण मनसा वाचा सोममवानयामि अथा न इन्द्र इद्विषो सपत्नाः समानसस्करत् यस्ते द्रप्सस्कन्दते यस्ते अग्नसग्रावच्युतो धिषणयोरुपस्थात् अध्वर्योर्वा परे वा यः पवित्रार्तं ते जुहोमि मनसा वषट्कृतज्ञस्वाहा देवानामुत्क्रमणमसि उपयामगृहेतोऽसि मधवे त्वपयामगृहेतोऽसि माधवाय त्वा उपयामगृहेतोऽसि शुक्राय त्वोपयामगृहेतोऽसि शुचाय त्वा उपयामगृहेतोऽसि नभसे त्वोपयामगृहेतोऽसि नभस्याय त्वा उपयामगृहेतोऽसि त्वोपयामगृहेतोऽस्योर्जे त्वा उपयामगृहेतोऽसि सहसे त्वोपयामगृहेतोऽसि सहस्याय त्वा उपयामगृहेतोऽसि तपसे त्वोपयामगृहेतोऽसि तपस्याय त्वा उपयामगृहेतोऽस्यग्नः सस्पदये त्वा इन्द्रा अग्नि आगतज्ञसुताङ्गेर्भ्यर्नभो वरेण्यम् अश्यपादम् धियेषिता
उपयामगृहेतोऽसेन्द्राग्निभ्यः अन्वेषते योने इन्द्राग्निभ्यः त्वा आघाय अग्निमिन्दते स्तृणन्ते बर्हिरानुषक येषामिन्द्रो युवासखाः उपयामगृहेतोऽस्यग्नेन्द्राभ्या अन्वेषते योनिरग्नेन्द्राभ्यां त्वा होमाः सश्चर्षणे धृतो विश्वे देवास अगत दास्वाग्सो दासुषसुतम् उपयामगृहेतोऽस्य विश्वेभ्यस्त्वदेवेभ्यः एषते योनिर्विश्वेभ्यस्त्वदेवेभ्यः विश्वे देवास अगदशृणुतम इमग्हवम् एदं बर्हिर्निषीदत उपयामगृहेतोऽस्य विश्वेभ्यस्त्वदेवेभ्य एषते योनिर्विश्वेभ्यस्त्वदेवेभ्यः इन्द्रमरुत्व इह पाहि सोमै यथा सार्यते अपेपत्सुतस्य तव प्रणेते तव शोरशर्मन्नाभिभाषन्ते कवयस्व यज्ञाः उपयामगृहेतोऽसेन्द्रायत्वा मरुत्वाद एषते योनिरिन्द्रायत्वा मरुत्वादे मरुत्वं तं वृषभं मा वृधानमकावारिं दिव्यज्ञ साशमिन्द्रम् विश्वासाहमवसे नोदनायोग्रज्ञ साहोदामिहदज्ञो वेमा उपयामगृहेतोऽसेन्द्रायत्वा मरुत्वाद एषते योनिरिन्द्रायत्वा मरुत्वादे उपयामगृहेतोऽसि मरुतो ओजसे त्वा सजोषा इन्द्रसगणो मरुद्भ्यः स्वामं व्यभवृत्रः शोहरविद्वान् जहि शत्रो ज्ञरपमृधो नुदस्वाधा भयं गृणहि विश्वतो नः उपयामगृहेतोऽसेन्द्रायत्वा मरुत्वाद एषते योनिरिन्द्रायत्वा मरुत्वादे महा इन्द्रो नृवदाचार्षणिप्रा उदद्विबर्हा अमिनः सहोभिः अस्मद्यग्वावृधे वीर्या योरपृथः सुकृत कर्तृभूत् उपयामगृहेतोऽसि महेन्द्रायत्वैषते योनिर्महेन्द्रायत्वा महा इन्द्रो योजसा पर्जन्यो वृष्टिमा इव स्तोमेर्वत्सस्य वावृधे उपयामगृहेतोऽसि महेन्द्रायत्वैषते योनिर्महेन्द्रायत्वा कदाचनस्तरेरसेनेन्द्रसश्चसि दासुषेः उपोपेन्नमघवन् भूय इन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रयुज्यस्युभे निपासि जन्मने तुरीयादित्यसवनन्द इन्द्रियमातस्था अमृतं दिव्यादित्येभ्यस्त्वा यज्ञो देवानां प्रत्येति सुम्नमादित्यासो भवतामृळयन्तः आवोर्वाचे समतर्वावृत्यादग्नहोश्चिद्यावरिवो पित्तरा सदा
दित्येभ्यस्त्वा इव स्वां वादित्यैषते सोमपेधस्तस्मिन् मत्स्वा श्रदस्मै नरोपचसे दधातन यदाशेर्दा लम्बादेव मम श्नुतः पुमान् पुत्रो जायते विन्दते वस्वथा विश्वारपयेधते गृहे वाममध्यस वितुर्वाममुष्टो दिवे दिवे वाममस्मभ्यग्नसावीः वामस्य क्षयस्य देवभूरे रया धिया वाम भाजस्य मा उपयामग्रे दोषि सावित्रोऽसि च नोदाश्च नो मयि धेहि जिन्वा यज्ञं जिन्वा यज्ञपातिं भगाय सवित्रे त्वा उपयामग्रे दोषि सुशर्मासि सुप्रतिष्ठान बृहदुक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य येषते यो नर्विश्वेभ्यस्त्वा देवेभ्यः इन्द्रमरुत्वा इह पाहि सोम यथा सार्याते अपि वत्सुतस्य तव प्रणेते तव शोरशर्मन्नावे वासन्ते कवयस्व यज्ञाः उपयामगृहीतोऽसीन्द्र उपयामगृहीतोऽसि हरिरसिहार्यो जनो हरिभ्यान्त हर्यो अर्धनस्थ सहसा मा इन्द्राय यस्ते देव सोमा स्वसनिर्भक्षो योगोसनेः तस्य द इष्टय जोषस्तुतस्तोमस्य सस्तो तस्योपाहोत उपाहोतस्य भक्षयामि युक्ष्वाहि केशिना हरे वृषणा कक्ष्यप्रा अथान इन्द्रसोमपागिरामपश्रुतिं जरा उपयामगृहीतोऽसीन्द्रायत्वा षोलशिन येषते यो निरिन्द्रायत्वा षोलशिने आतिष्ठवृत्रहन् रथैः युक्त्वा ते ब्रह्मणा हरे अर्वाचेनज्ञसुते मनो ग्रावाः गृणोतु वग्नुनाः उपयामगृहीतोऽसीन्द्रायत्वा षोलशिन येषते यो निरिन्द्रायत्वा षोलशिने इन्द्रमिद्धरे वहतो प्रादिदृष्टशवशम् ऋषीणां च स्तुतिरुपयज्ञं च मानुषाणाम् उपयामगृहीतोऽसीन्द्रायत्वा षोलशिन येषते यो निरिन्द्रायत्वा षोलशिने यस्मान्न जातः परो अन्न अस्ति य आविवेश भुवनानि विश्वा प्रजापतिः प्रजया सज्ञररोणस्त्रीणि ज्योतिर्गणेशि सचते स षोडशी इन्द्रश्च सम्राट् वरुणश्च रजतौ ते भक्षं चक्रतुरग्रहीतम् तयो रामणो भक्षं भक्षयामि वाग्देवी जोषाणा तृप्यदसः प्राणेन स्वाहा
ओजस्वन्नोजस्वाग्नस्त्वं देवेष्वसे ओजस्वानहं मनुष्येषु भूयसम् अदृश्रमस्य केतवो विरश्मयो जनो अणो भ्राजन्तो अग्नयो यथा उपयामगृहेतस्य सौर्यायत्वा भ्राजयेषते यो न सौर्यायत्वा भ्राज सौर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वनहं मनुष्येषु भूयसम् पदोत्यं जातवेदसम् देवं वाहन्ति केतवः दृशे विश्वाय सौर्यम् उपयामगृहेतस्य सौर्यायत्वा भ्राजयेषते यो न सौर्यायत्वा भ्राजे सौर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वानहं मनुष्येषु भूयसम् चित्रं देवानामुदगादने गञ्चक्षुर्मित्रस्य वरुणस्य अग्नेः अप्रद्यवा पृथिवी अन्तरिक्षज्ञसौर्य आत्मा जगतस्तस्तुषश्च उपयामगृहेतस्य सौर्यायत्वा भ्राजयेषते यो न सौर्यायत्वा भ्राज सौर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वानहं मनुष्येषु भूयसम् विन इन्द्रमृधो जहिनी चायज्जपृतन्यतः यो अस्मान् अभिदा सत्यधरङ्गमयतमः उपयामगृहेतसेन्द्रायत्वा उपयामगृहेतसेन्द्रायत्वौजस येषते यो निरिन्द्रायत्वौजसे उपयामगृहेतोऽसि विमृध येषते यो निरिन्द्रायत्वा विमृधे वाचस्पतिं विश्वकर्माणमोदये मनोजुबम्बाजे अद्याहुवेमा स नो विश्वानि हवनानि जोषद्विश्वशम्भो प्रवसे सधुकर्मा उपयामगृहेतसेन्द्रायत्वा विश्वकर्मण येषते यो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मन् हविषा वावृधान स्वयं यजस्व पृथिवी मुदद्य मुह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु उपयामगृहेतसेन्द्रायत्वा विश्वकर्मण येषते यो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मन् हविषा वर्धनेन त्रोदरमिन्द्र मकर्णोरयुध्यम् तस्मै विषस्समनमन्तपूर्वीरयमुग्रो विहव्यो यथा सत् उपयामगृहेतसेन्द्रायत्वा विश्वकर्मण येषते यो निरिन्द्रायत्वा विश्वकर्मणे उपयामगृहेतस्यग्नये गायत्रच्छन्दसङ्गृह्णामीन्द्रायत्वा त्रिष्ठच्छन्दसङ्गृह्णामि
विश्वेभ्यस्त्वा देवेभ्यो जगच्छन्दसङ्गृह्णाम्यनुष्टप्तेऽभिगरः वृषीणां त्वा पद्मनाथो नामि कुकोणनानां त्वा पद्मनाथो नामि बन्धनानां त्वा पद्मनाथो नामि मध्वन्तमानां त्वा पद्मनाथो नामि शुक्रं त्वा शुक्र आधो नाम्यन्नारोपे सूर्यस्य रश्मिषु ककुहग्नरूपं वृषभस्य रोचते बृहत्सोमस्य पुरोग शुक्रस्य पुरोगः यत्ते सोमदाभ्यन्नामजाग्रीवे तस्मै त्वा गृह्णामि तस्मै ते सोमाः यस्वाहा उषिक्त्वं देव सोमाग्ने प्रियं पाथोऽपि वशे त्वं देव सोमेन्द्रस्य प्रियं पाथोऽपि अस्मत्सखात्वं देव सोम विश्वेश देवानां प्रियं पाथोऽपि
गुणगणैकतानस्य अपार कारुण्य सौशील्य सौहार्द सौंदर्य वात्सल्य ऐश्वर्य महोददे जगद्रक्षणार्थम् अवतीर्णस्य श्री वेंकटाचल निवासिनः श्री श्रीनिवास स्वामिनः प्रीत्यर्थम् श्री श्रीनिवासस्य दिव्यमहिष्याः जगत्कारणभूतायाः नित्यानवायिन्याः अर्चावतारस्वरूपिण्याः श्री पद्मावती नायक्याः प्रीत्यर्थम् राजराष्ट्राभिवृद्ध्यर्थम् लोकक्षेमाभिवृद्ध्यर्थम् त्रिदिन संकल्पित पवित्रोत्सव कर्मणि द्वितीय दिवसे प्रातः हवनाख्यकाले पंचसूक्तादि हवनम् होष्ये अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुवा ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्कुलग् स्वाहा ओम पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति स्वाहा ओम एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतन्ति विश्वाहा ओम त्रिपादोर्भवते पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् यक्रामत् शासनानशने अभिस्वाहा तस्मात् विराजजायत विराजो अधिपूरुषः स जातोऽतिरुच्यत पश्चात् भूमिमधो पुरस्वाहा यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाद्यम् ग्रीष्म युध्मः शरद्भिः स्वाहा ओम सप्तास्यासन्वहृदयः त्रिसप्तसमिधः कृताः देवा यज्ञन्दन्वानाः अवध्रम् पुरुषम् वसुम् स्वाहा ओम तयज्ञम् बलिः प्रोक्षन् पुरुषम् जातमकृतः तेन देवायुक्त साध्याश्रयश्चे स्वाहा ओम तस्मात् यज्ञात् सर्वहुतः सम्भृतम् हृदहाद्यम् वसुगुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये स्वाहा ओम तस्मात् यज्ञात् सर्वहुतः हृदः सामान्ययज्ञे छन्दागुणयज्ञे तस्मात् यजस्तस्मात् जायत स्वाहा ओम तस्मादश्वाजायन्त एकेतो भयादतः गावो यज्ञे तस्मात् जाता जावय स्वाहा ओम यत्पुरुषम् यदधो कल्पयन् मुखयमस्य गो बाहु कावोरो पादामुच्यते स्वाहा ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ओरोदरस्येद्वैष्यः तद्भ्यागुम् शूद्रो जायत स्वाहा ओम चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत स्वाहा ओम नाभ्यासीदन्तरिक्षम् शीर्ष्णोऽद्यो समवर्तत पद्भ्याम् भूमिर्जः श्रोत्रात् तथा लोकागुमकल्पयन् स्वाहा ओम वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु भारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन्यदास्ते स्वाहा ओम धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिसहस्रः तमेवम् विद्वान् अमृतयो भवति नान्यः पन्थः यज्ञाय विद्यते स्वाहा ओम यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहागम् महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ओम विष्णोर्नगम् वीर्याणि प्रवादयः पार्थिवानि ममेरजागुम् श्रेयोस्तभायुत्तरगुम् सस्तम् विचक्रमानस्थे द्वारकाय विष्णोरदातमसि विष्णोः पृष्ठमसि विष्णोस्नप्ते स्व विष्णोस्योरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे स्वाहा ओम तदस्य प्रियमभिवादोऽस्य नरो
नेत्रदेवयवो वदन्ति वरुक्रमस्य शैवम् धरित्वा विष्णोः परे परमे मध्वोत्सस्वाहाम् प्रदद्विष्णुस्तपदे वीर्याय मृगोणभीमः कुजरो गिरिष्टाः यस्योर्षत्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाः स्वाहा ॐ परोमात्मया धनुवावृधाना न ते महित्वमन्नुस्तवन्ति उभे ते विद्मर्गते पृथिव्या विष्णोदेवत्वम् परमस्य विद्ये स्वाहा विचक्रमे पृथिवी मेषहेताम् क्षेत्राय विष्णुर्मनुषेषुस्यन् ध्रुवासोऽस्य कीलयोजनासः वृक्षितिगुं सुजनिमाजगार स्वाहा ॐ त्रिदेवः पृथिवी मेषहेताम् विचक्रमे सदस्य सम्मयित्वा प्रविष्णुरस्तमस्तवीयानि वेदगृह्यस्य स्थविरस्य नाम स्वाहा मतो देवा वन्दनो युधो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानिदेवपदम् समूढवस्य भागम् स्वे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपाजाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यत यतो व्रतानि वर्तते इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवि वदक्षराजदर्ग स्वाहा तद्विप्रासो विपन्यवोजराग्रवागं सस्यमिन्धते विष्णोर्यः परमं पदक स्वाहा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णसुरसृताम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः स्वाहा ताम् महावः जातवेदो लक्ष्मीमनवकामिनीम् यस्याम् हिरण्यम् विन्द्येयगामश्वम् पुरुषाणाम् स्वाहा अश्वपूर्वाम् प्रपद्भ्याम् अस्तिनादप्रभोषीम् प्रियम् देवीमुपह्वये श्रीमा देवी दुषताम् स्वाहा काम् सोऽस्मताम् हिरण्यप्राकाराम् आर्ताम् ज्वलन्तीम् धृताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्ताम् विहोपह्वये श्रियम् स्वाहा ॐ चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवयुष्टामुदाराम् ताम् पद्मीमीम् शरणमहम् प्रपद्ये लक्ष्मीम् यस्यात्मारुणे स्वाहा ॐ आदित्यवर्णे तपसोऽपि जातो वनस्पतिस्तव वृक्षोऽभिविल्वः तस्य फलानि तपसा न दन्तमायान्तरायाश्च बाह्या लक्ष्मीम् स्वाहा ॐ उपवितुमाम् देवतसः कीर्तिश्च मणिना सह प्रादुर्भूतस्वरान्तेऽस्मिन् कीर्तिमूर्तिम् ददातु मे स्वाहा श्रुतिवासामराम् लक्ष्मीर्नाशयाम्यः अभोजनसमृद्धिम् च सर्वाम् मे गृहात् स्वाहा गन्धद्वारान्तरादशान् नित्यपुष्पान् करिष्येम् ईश्वरीकम् सर्वभूतानाम् तामिहोपह्वये श्रियम् स्वाहा ॐ मनसः काममागोनिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्यस्य महि श्रीयताम् यशः स्वाहा कर्तेण न प्रजा भूता मयि सम्भव कर्तमा श्रियम् वाचय मे कुले मातरम् पद्ममालिनीम् स्वाहा प्रसृजन्तु स्निग्धानि चिक्लीतरसमे गृहे निजदेवीम् मातरम् श्रियम् वाचय मे कुले स्वाहा आर्द्राय करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा महावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं प्रभो गङ्गावदास्य स्वाहा विन्देयं विद्महे विष्णुपत्नी च धीमहि लक्ष्मी प्रचोदयात् स्वाहा नाद्यो वरिणान्तरिक्षं महित्वा उपस्थे वेदे विदितेर्निमन्नादमन्नाद्यायात् ते स्वाहा आयङ्गो पृष्ठरक्रमेतसनन्मातरं पुनः पितरं च प्रयन् सुस्वाहा त्रिगुणसद्धामविराज विवाक्पतङ्गाय शुश्रिये प्रत्यस्य महद्यवे स्वाहा
अस्य प्राणादमानत्यन्तश्चरतिरोचनां व्यक्षन्महिषस्सु स्वाहा यद्वा क्रुद्धप्रावमन्युनायतवर्त्या सुकल्पमग्ने दत्तभवनस्तोऽयमसि स्वाहा यत्ते मन्यपरान्तस्य पृथिवी मनदध्वरे आदित्या विश्वे दद्धेमासवस्तु स्वाहा मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्षर्मण स्वाहा देवी हिरण्यगर्भिणी देवी प्रसोमवी समुद्रपति सावित्री अनो देवी मह्यगी आदरणी महाविधिष्ठा शृंगे शृंगे यज्ञे यज्ञे विभीषणे स्वाहा इन्द्रपत्नी व्यापिनी सरस्वतीना वायुमती सुरदेवी श्रियन्धाराजा सत्यं द्रौपदमेदिनी स्वाहा स्वपरिषद्गंगाय स्वाहा ओम विष्णुपत्नी महीं देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां स्वाहा धनुर्धराय विद्महे धीमहि तन्नो धरा प्रचोदयात् स्वाहा नीलां देवीं शरणमहं प्रपद्ये सुदरसे नमः घृतमगीसविधराधिपत्ये पयस्वतीरन्तिराशानोऽस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषानासहस्रमाधरिष्वोतवायः सन्तमानावाता अभिनोभणन्तु विष्णुम्भोधिनो भरणपृथिव्या अस्येषानादिगतो विष्णुपत्नी स्वाहा विष्णुपत्नी च विद्महे श्रीभूसखे च धीमहि तन्नो नीला प्रचोदयात् स्वाहा स्वाहा अग्नय इदं भुव स्वाहा वायवेदं ओम स्वाहा सूर्य ओम भूर्भुवः स्वः स्वाहा प्रजापतय इदं अदितेन्वमग्रस्थाः स्वदेन्वमग्रस्थाः देवप्रसादेः परिवार देवता हवनं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व वनस्पतेन मन्यस्व देवसविदप्रसवा ओम श्रीवत्सायै स्वाहा ओम वनमालायै स्वाहा ओम योगमायायै स्वाहा ओम वैष्णव्यै स्वाहा ओम विमलायै स्वाहा ओम सृष्ट्यै स्वाहा ओम उत्कर्षिण्यै स्वाहा ओम प्रज्ञायै स्वाहा ओम सत्यायै स्वाहा मैशान्यै स्वाहा ओम अनगम्बायै स्वाहा ओम पितामह्यै स्वाहा ओम व्याप्त्यै स्वाहा ओम कान्त्यै स्वाहा ओम तृप्त्यै स्वाहा ओम श्रद्धायै स्वाहा ओम विद्यायै स्वाहा ओम जयायै स्वाहा ओम क्षमायै स्वाहा ओम शान्त्यै स्वाहा ओम शङ्किने स्वाहा ओम चक्रिणे स्वाहा ओम गदिने स्वाहा ओम खड्गिने स्वाहा ओम पद्मिने स्वाहा ओम मुसलिने स्वाहा ओम शार्ङ्गिने स्वाहा ओम वज्रिणे स्वाहा ओम इंद्राय स्वाहा ओम अग्नेय स्वाहा ओम यमाय स्वाहा ओम नृदे स्वाहा ओम वरुणाय स्वाहा ओम वायवे स्वाहा ओम कुबेराय स्वाहा ओम ईशानाय स्वाहा भगवदभिमुखे ओम नमो भगवते वैनतेयाय स्वाहा ईशान्यां ओम रामविश्वक्सेनाय स्वाहा ओम बलागिन्यै स्वाहा ओम धृत्यै स्वाहा ओम लज्जायै स्वाहा ओम ज्येष्ठाय स्वाहा विद्यायै स्वाहा ओम वास्तुपुरुषाय स्वाहा ओम क्षेत्रवाराय स्वाहा ओम लक्ष्मी स्वाहा ओम वनमान्यै स्वाहा ओम शत्यै स्वाहा ओम सुपर्णाय स्वाहा ओम चण्डे स्वाहा ओम प्रचण्डे स्वाहा ओम वनमालिन्ये स्वाहा मायायै स्वाहा श्रद्धायै स्वाहा कान्त्यै स्वाहा बलागिन्ये स्वाहा ओम कालनायिके स्वाहा वनमालिन्ये स्वाहा ओम चक्राय स्वाहा ओम विभीषकाय स्वाहा सत्ये स्वाहा दुष्टे स्वाहा सृष्टे स्वाहा क्रियायै स्वाहा ओम जयायै स्वाहा भीषकाय स्वाहा शीतलाय स्वाहा पद्मनिधे स्वाहा शंकरदे स्वाहा सत्याय स्वाहा ओम शांकर्ये स्वाहा शांत्यै स्वाहा कीर्त्यै स्वाहा क्षमाय स्वाहा जयाय स्वाहा वास्तुपुरुषाय स्वाहा क्षेत्रवाराय स्वाहा मायाय स्वाहा ओम शांकर्ये स्वाहा संपद्देव्ये स्वाहा गोमालक्ये स्वाहा जयाय स्वाहा विजयाय स्वाहा ओम सर्वेभ्यः श्री विष्णुपार्षदेभ्यः परिवारेभ्यः स्वाहा भू स्वाहा ओम भू स्वाहा अग्नेयम् ओम भू स्वाहा वायुवेदम् ओम स्वाहा सूर्यायम् ओम भूर्भुवः स्वाहा प्रजापतिम् अदितेन्वमग्रस्थाः प्राणायाम्या श्री भगवदाज्ञा भगवत्प्रीत्यर्थम् श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीपतेः पुरुषोत्तमस्य श्रीमद्किलाण्डकोटि ब्रह्माण्ड नायकस्य आदिवराह क्षेत्र निवासिनः श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ
अस्याः देवदेव्याः भगवत्याः श्री पद्मावती नायक्याः प्रीत्यर्थम् सांवत्सरिकोत्सवानाम् एवम् औपचारिका सांस्पर्शिका व्यवहारादिभोगानां त्रिमित्वानां काम्यानां सर्वेषां न्यूनातिरेकशान्त्यभ्यन्तरीणसङ्कल्पितोत्सवक्रमणि श्रीपाञ्चरात्र भगवत् शास्त्रोक्त प्रकारेण द्वितीय दिवसे प्रातःकाल समये प्रातर्हवनाख्यकाले सुष्टकृत परिवार प्रायश्चित्तावनं होष्ये तेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसेन ओम नमो नारायणाय अग्नये सुष्टकृते स्वाहा अग्नये सुष्टकृतयेधम् शौनप्राय परमेष्ट्यात्रे वासुदेवाय स्वाहा ज्ञानप्राय प्रजात्मे संकरणाय स्वाहा रावणप्राय विश्वात्रे प्रतुनाय स्वाहा ओम वामनप्राय विरुद्धात्मनुद्धाय स्वाहा मानप्राय सर्वात्मने श्रीमते नारायणाय स्वाहा शौनप्राय परमेष्ट्यात्रे वासुदेवाय स्वाहा ज्ञानप्राय पुरुषात्मने ओम रावणप्राय विश्वात्रे स्वाहा ओम मानप्राय विरुद्धात्मनुद्धाय स्वाहा लावणप्राय सर्वात्मने श्रीमते नारायणाय स्वाहा शौनप्राय परमेष्ट्यात्रे वासुदेवाय स्वाहा ज्ञानप्राय पुरुषात्मने संकरणाय स्वाहा ओम रावणप्राय विश्वात्मने प्रतुनाय स्वाहा लावणप्राय नित्यात्मने निरुद्धाय स्वाहा लावणप्राय सर्वात्मने श्रीमते नारायणाय स्वाहा शौनप्राय परमेष्ट्यात्मने वासुदेवाय स्वाहा ज्ञानप्राय पुरुषात्मने संकरणाय स्वाहा रावणप्राय विश्वात्मने प्रतुनाय स्वाहा लावणप्राय नित्यात्मने निरुद्धाय स्वाहा लावणप्राय सर्वात्मने श्रीमते नारायणाय स्वाहा अवंतनो यद्वाभिष्टुविचक्रमे पृथिव्या सप्तनाभ्य स्वाहा विदम्भिष्टुविचक्रमे त्रेधानि देवनं समर्पयामि श्री स्वाहा ओम त्रीणि पदाभिचक्रमे विष्णुर्गणादाभ्यः द्वादशानि धारयं स्वाहा ओम विष्णु कर्माणि पश्यतेन्द्राणि पश्यतेन्द्रस्य सखा स्वाहा ओम तद्विष्णु परमपदं सदा पश्यन्ति सूर्यः दिव्यपदकृता जग् स्वाहा तद्विप्रागोपन्यवो जातुरागं सुमिन्धते विचार्य परमपदं स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भूर्भो स्वः स्वाहा अदितेन मग्गस्थाः नमग्गस्थाः स्वरेन मग्गस्थाः तप्रासादे वाद्यम्
విశేషంగా ఉన్నప్పుడైతే వారందరికీ తగినటువంటి వారి విధంగా వారిని ఆశీర్వదించడం అనేటువంటిది విధానం. అలాగే అధిక ఆతిథ్యం కానిప్పుడు वात्सल्यमहोदये जगद्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवासस्वामिनः प्रीत्यर्थम् जगत्कारणभूतायाः नित्यान्नवाहिन्याः श्री शुकपुरिनिवासिन्याः श्री पद्मावतीनायिक्याः प्रीत्यर्थम् राजराष्ट्राभिवृद्ध्यर्थम् लोकक्षेमाभिवृद्ध्यर्थम् अस्मिन् आलये नित्यनैमित्तिकानां काम्यानां सर्वेषाम् औपचारिक सांस्पर्शिक अव्यवहारिकादिकैङ्कर्येषु मध्ये सम्भावित मंत्रलोप तंत्रलोप स्वर विपर्यास भक्तिलोप श्रद्धालोप द्रव्यलोपादि नानाविधलोप प्रायश्चित्तार्थम् न्यूनातिरेकशान्त्यर्थम् त्रिजन संकल्पित पवित्रोत्सव कर्मणि द्वितीय दिवसे प्रातः हवन आख्यकाले सद्य पूर्णाहुति हवनम् होष्ये भगवतो बलेन भगवतो वीर्येण भगवत तेजसा भगवतः कर्मणः भगवतः कर्म करिष्यामि अदितेन मन्य अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देव सवितः प्रसुभा एकम् द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट
नव दश एकादश द्वादश ॐ नमो भगवते वासुदेवाय सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्रा सप्तधात्वा युजन्ते सप्तयोनिरावणस्वाहृते इदं विष्णुर्विचक्रमे त्रेधानिदुषे पदम् समोरस्य मागुं सुरे स्वाहा पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं मे पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ॐ वसोर्धारान् जुहोति वसोर्मेधारा सदिवाय सौयते कृतस्य वाय नमेषाधारामश्विल्लोके पिन्नमानोपतिष्ठित आज्येन जुहोति तेजो वाज्यन्ते जो वसोर्धारास्मै तेजोरुद्धो कामाय धारा कामानेव ॐ नमो भगवते वासुदेवाय षट् प्रसादे नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नमः वहनीयाय महावेद्ये नमो नमः काण्डद्वयोपाध्याय कर्म ब्रह्मस्वरूपिणे दुर्गाभर्गरूपाय यज्ञेशाय नमो नमः शङ्खचक्रधरं देवं किरीटार्विभूषितमग्निमण्डलमध्यस्थं ध्यायेद्यज्ञपतिं हरिम्
నమో వెంకటేశ పరదా దిమ్మా పవిత్రం జ్యోతిష్మాగమానం మహస్వద అమృతస్య ధారామహుదాదోహమానం శరణం లోకే దురితాం దధాతు పరమం పదం సదా పశ్యంతి సూరయః వజక్షురాదదం తద్విప్రాదో విమన్యవో జాతృవాగం సస్యమిందతే విష్ణోర్య పరమం పదం యా అనంతరాయ సర్వస్తోమోదిహార్తమహర్భవతి సర్వస్యాం తే సర్వస్య తే సర్వమేవ దేనాప్నోతే సర్వజ్ఞయతే.
गणः शोभनस्
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ